आत्मघातोऽपि हिंसैव न कार्योऽतः कदाचन पतनगलबन्धाद्यर्विषभक्षादिभिस्तथा दुःखलज्जाभयक्रोधरोगाद्यप्रतिकारणात् धर्मार्थमपि कश्चिद् हन्यान्यस्वं न वा परं तीर्थेऽपि नैव कर्तव्यमात्मघातो मुमुक्षुभिः नैवापि मोक्षपुण्याप्तिभावात्कारः स तत्र च भगवान् सर्वकर्तस्तु दयालुः सर्वरक्षकः स एव नाशकः सर्वसङ्कटानां सदा मम भगवान् कुरुते यद्विहितार्थमेव तत्सदा प्रारब्धं मे तदिच्छैव स एव तारको मम नूनं नक्ष्यन्ति मे विघ्ना पापदोषाश्च दुर्गुणा नूनं प्राप्स्याम्यहं शान्तिमानन्दं परमं सुखं यतो मां मिलितः साक्षादक्षरपुरुषोत्तमः निश्चयेन तरिष्यामि दुःखजातं हि तद्बलात् विचारैवं बलं रक्षेत् नाश्रितो निर्बलो भवेत् आनन्दितो भवेत् नित्यं भगवद्बलवैभवात् सीवनं मलमूत्रादिविसर्जनं स्थलेषु च शास्त्रलोकनिषिद्धेषु न कर्तव्यं कदाचन शुद्धिः सर्वविधा पाल्य बाह्या चाभ्यन्तरा सदा शुद्धिः प्रियप्रसिद्धे च शुद्धिमती जने हरिः। जय स्वामीनारायण।